नमः शचीवृन्दाभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः इत्यादि नवग्रहदेवताभ्यो अनोल्लगोत्रोद्भवस्य सत्यारेड्डी नामधेयस्य उमादेवी नाम्न्याः प्रवीण कुमार रेड्डी नामधेयस्य सुमा नाम्न्याः अनीश कुमार नामधेयस्य सह कुटुंबानां गोत्रोद्भवस्य आंजनेयुलु नामधेयस्य मीना नाम्न्याः कल्याण नामधेयस्य मंजुला नाम्न्याः सत्या नामधेयस्य सह कुटुंबानां क्षेमस्थैश्वर्य विजयवीर्य भैश्वर्य यजमानस्य शाण्डिल्यगोत्रोद्भवस्य हस्तानक्षत्रो जातस्य शाम्राव नामधेयस्य तद्धर्मपत्न्याः रोहिणी नक्षत्रो जातायाः विनोदा नाम्न्याः चिरंजीवी उत्तराभाद्रा नक्षत्रो जातस्य कृष्णा नामधेयस्य तद्धर्मपत्न्याः शतभिषा नक्षत्रो जातायाः सिन्धुश्री नाम्न्याः चिरंजीवी उत्तरा नक्षत्रो जातायाः अद्विती नाम्न्याः सह कुटुंबानां यजमानस्य काश्यपगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रो जातस्य मोहन नामधेयस्य तद्धर्मपत्न्याः पुष्यमी नक्षत्रो जातायाः पूर्णिमा नाम्न्याः चिरंजीवी अनुराधा नक्षत्रो जातस्य तनौ नामधेयस्य कुटुंबानां यजमानस्य कौशिकगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रो जातस्य जयतीर्थाचार्य नामधेयस्य तद्धर्मपत्न्याः पूर्वाभाद्रा नक्षत्रो जातायाः शान्ति नाम्न्याः सुप्रीति नाम्न्याः चिरंजीवी राहुल नामधेयस्य सौम्या नाम्न्याः सह कुटुंबानां अपवित्र धूपमाघ्रापयामि दीपं दर्शयामि कुक्षौतसागरा सर्वे सप्तदीपावसुन्दर ऋग्वेदोऽथ यजुर्वेदः सामवेदो अह्यतरमणा अङ्गैस्तहिता सर्वे कलशां समाशिता अत्र गायत्री सावित्री शामानस्य दुरितक्षयकारकाः सर्वे समुद्रा सरिततीर्थानि जलदानद आयान्तु यजमानस्य आयुष्काम्यार्थसिद्धये बृहतीरणूनाः तदप्रेषश्लोको भगीतो मरुतप्रवेष्ठारो मरुत्तस्यावसनगृहे आविष्यतस्य कामप्रेर्विश्वे देवाः सभासद इति ॐ सवित्रज्येष्ठास्वरणस्य मध्यात्मनानायन्ति निमिषमानः इन्द्रो यावद्वेनः इदन्तमधितिष्ठामि यो माकश्चाभिदासति इति उदगग्रे विष्णवो देवी प्रतिपश्याम्यापः दक्षिणं पादमवने निजेऽस्मिन् राष्ट्रयन्द्रियं दधामि सव्यं पादमवने शवनारायण माधव गोविन्द विराजो दोहमसीय इति द्वितीयं प्रास्य केशवनारायण माधव गोविन्द मयूरोः पत्यायै विराजः इति तृतीयं प्रास्य केशवनारायण पुरस्ताद् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं परमस्तुतेनः ध्रुवन्तयिन्द्रश्चाग्निश्च राष्ट्रं धावयतां ध्रुवाणि महाराजवर्मणः प्रपौत्राय यदुमहाराजवर्मणः पौत्राय वसुदेवमहाराजवर्मणः पुत्राय श्री श्रीनिवासवर्मणे साक्षात् नारायणाय भोजराजवर्मणः पौत्रीं भीष्मकमहाराजवर्मणः पुत्रीं महालक्ष्मीं श्रीरूपिणीं कन्यामहाराजवर्मणः प्रपौत्रीं सुधर्ममहाराजवर्मणः पौत्रीं आकाशमहाराजवर्मणः पुत्रीं पद्मावती नाम्नीं महालक्ष्मी अधिष्ठात्रीं कञ्जलोकमुदमूत सर्वं तन्नो नक्षत्रमभिजित्य श्रियन्दधात्मरणीयमानं महे विष्णुवज्यते येनन्ते अस्याज्ञातयः पतिर्बन्धेषु वन्दनो मङ्गलो सुमुहूर्ते सावधान सुलग्ना सावधान समेधपश्चात् सौभाग्यमस्मै दत्वायाथास्तं विपरेतन माङ्गल्यं तन्तुनानेन जगज्जीवनं पारमेष्ठं राज्यमहाराजमहाधिपत्यमयं समन्तवर्य ईशात् सार्वभौमस्य दधाति श्रियङ्गसानामृतत्वमायन् भवन्ति सत्या सामितामितद्रौ यजमानस्य शाण्डिल्यगोत्रोद्भवस्य हस्तानक्षत्रो जातस्य शाम्राव नामधेयस्य तद्धर्मपत्न्याः रोहिणी नक्षत्रो जातायाः
विनोदानाम्न्याः चिरञ्जीवी उत्तराभाद्रा नक्षत्रो जातस्य कृष्णानाम्न्याः कृष्णानामधेयस्य तद्धर्मपत्न्याः शतभिषा नक्षत्रो जातायाः सिन्धुश्रीनाम्न्याः चिरञ्जीवी उत्तरा नक्षत्रो जातायाः अद्वितीनाम्न्याः यजमानस्य काश्यपगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रो जातस्य मोहन्नामधेयस्य तद्धर्मपत्न्याः पुष्यमी नक्षत्रो जातायाः पूर्णिमानाम्न्याः चिरञ्जीवी अनुराधा नक्षत्रो जातस्य तनूनामधेयस्य सह कुटुम्बानाम् यजमानस्य कौशिकगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रो जातस्य जयतीर्थाचार्यनामधेयस्य तद्धर्मपत्न्याः पूर्वाभाद्रा नक्षत्रो जातायाः शान्तिनाम्न्याः चिरञ्जीवी सुप्रीतिनाम्न्याः चिरञ्जीवी राहुलनामधेयस्य सौम्यानाम्न्याः सह कुटुम्बानाम् निदानम्बरेषु य गुह्येषु व्रतेषु चतुष्कभर्दा युवतिः सुपेशा घृतप्रतीक वयुना निवस्ते तस्यां सुपर्ण वृषण निषेधदुर्यत्र देवदधिरे भागधेयो एकः सुपर्णः स सामुद्रमाविवेश स इदं विश्वं भुवानं विचष्टे तम्बागे न मनसा पश्यमन्ति तस्तं मातारेळ्ळि सपोरेळ्ळि मातरो